सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं दम्भोद्भव नाम राजा आसीत्। मत्सदृशः वीरः त्रिषु लोकेषु अपि नास्ति इति भावयन् गर्वेण व्यवहरति स्म सः। अथ कदाचित् कश्चन सज्जनः तम् अवदत्, गन्धमादनपर्वते उभौ तपोनिरतौ स्तः। नरः नारायणः चेति तयोः नाम। तौ जेतुं कोऽपि न शक्नुयात् इति। तपस्विनोः तयोः जये कः क्लेशः इति चिन्तयन् दम्भोद्भवः सैन्येन सह गन्धमादनपर्वतादिशि प्रस्थितवानेव। नरनारायणौ राजानं स्वागतीकृत्य सत्कृत्य आगमनकारणं पृष्टवन्तौ। तदा राजा अवदत्, अहं भवद्भ्यां सह युद्धाय आगतः इति। अयं तु आश्रमः, अत्र क्रोधलोभादयः न तिष्ठन्ति, अस्त्रशस्त्रादिप्रयोगः अपि न भवति। पृथिव्यां सन्ति एव बहवः क्षत्रियाः, तैः सह युद्धं क्रियताम् इति अवदत् नारायणः। मया तु भवद्भ्यां सह एव युद्धं करणीयम् इति दृढस्वरेण अवदत् दम्भोद्भवः। आवयोः तपसः भङ्गाय प्रयासः मास्तु इति अवदत् नरः। तथापि राजा युद्धेच्छां परित्यक्तुं न सज्जः। अन्ते नरः अवदत्, अस्तु नाम, सेना सज्जीक्रियताम्, अहं युद्धाय सज्जः अस्मि इति। दम्भोद्भवः तदीयाः सैनिकाः च नरम् उद्दिश्य बाणप्रयोगे उद्यताः अभवन्। तदा नरः कांश्चन दर्भान् अभिमन्त्र्य भूमौ अक्षिपत्। तदनन्तरक्षणे एव दम्भोद्भवस्य मुखं, नासिका, कर्णौ, नेत्रे च दर्भाङ्कुरैः पूर्णानि। सैनिकाः अपि एतामेव दशां प्राप्तवन्तः। एतस्मात् भीतः दम्भोद्भवः नरस्य पादौ गृहीत्वा क्षमां याचितवान्। तदा नरः दर्भप्रयोगं प्रतिसंहृत्य दम्भोद्भवम् अवदत्, अयि राजन्, इतः परम् एवं मा व्यवह्रियताम्। प्रजानां पालनं, जितेन्द्रियता, अहङ्कारशून्यता इत्यादीनि राज्ञः लक्षणानि। राजा कदापि गर्वेण न व्यवहरेत्। इतः परं सर्वदा प्रजाहितमेव चिन्तयन् सत्कीर्तिम् अवाप्नुहि इति। नरनारायणोः आशीर्वादं प्राप्य सन्तुष्टान्तरङ्गः सन् ततः प्रतिगतः दम्भोद्भवः। अनन्तरकाले प्रजावत्सलः इति सत्कीर्तिं प्राप्तवान्।